ମୁଁ ଶ୍ରୀମଦ୍ ଭଗବତ ଗୀତାର ଦିନକୁ ପାଞ୍ଚଟା ପାଞ୍ଚଟା ଶ୍ଲୋକ ପଢ଼ିବି, ଆପଣମାନଙ୍କୁ ପଢ଼ିକି ଶୁଣିବି, ଆପଣମାନେ ଶୁଣନ୍ତୁ। ଆଜି ଦ୍ୱାଦଶ ଅଧ୍ୟାୟର ପାଞ୍ଚଟା ଶ୍ଲୋକ ପଢ଼ୁଛି। ଓମ୍ ଶ୍ରୀ ପରମାତ୍ମନେ ନମଃ। ଶ୍ରୀମଦ୍ ଭଗବଦ୍ ଗୀତା ଅଥ ଦ୍ୱାଦଶୋऽଧ୍ୟାୟः। अर्जुन ଉବାଚ एवं सततयुक्ता ये भक्त्वास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे मुक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवं संयमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ଜୟ ଶ୍ରୀକୃଷ୍ଣ।